चरणारविन्दजनधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये स्वस्ति श्री क्रोधिनाम संवत्सरे दक्षिणायने वर्षर्तौ श्रावणमासे कृष्णपक्षे अमायां तथौ वासरः वासरस्तु शुभवासरयुक्तायां शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ सर्वेषां भक्तजनानां तत्तद्गोत्राणां तत्तत्नामधेयानां धर्मपत्नी समेतानां सपुत्रकानां सपौत्रकानां सह कुटुम्बानां साङ्गसपरिवार श्री गंगा गौरी समेत गौरी शंकरस्वामी देवता प्रीत्यर्थं चंडीश्वर देवता प्रीत्यर्थम् अस्मिन् संकल्पिता अमायां तिथि प्रदोषकाल समये श्री चंडीश्वर देवता प्रीत्यर्थं प्रदोषकाल चंडीश्वर देवता अर्चना आराधनांगत्वेन सर्वेषां भक्तजनानां श्रीमान् श्रीमतः कौशिकसगोत्रोऽस्य शिवराङ्कृष्णशर्मनामधेयस्य धर्मपत्नी समेतस्य सह कुटुम्बस्य सपरिवारस्य कौशिकसगोत्रोऽस्य वेङ्कटसुब्रह्मण्यवरप्रसादनामधेय ततः कुटुम्बानां श्रीमान् श्रीमतः अर्जमानस्य पौडपळ्ळगोत्रोऽस्य नागेश्वररावरामधेय ततः कुटुम्बानां वृदाळगोत्रोऽस्य रामारावरामधेय ततः कुटुम्बानां श्रीमान् श्रीमतः अर्जमानस्य मिथुनकुलगोत्रोऽस्य पाण्डुरङ्गारावनामधेय ततः कुटुम्बानां श्रीवत्ससगोत्रोऽस्य सपरिवारस्य सर्वेषां भक्तजनानां चपण्डि अस्माकं सह कुटुम्बानां क्षेमस्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम सह कुटुम्बानां सर्वेषां भक्तजनानां आयुरारोग्य सकल ऐश्वर्य अभिवृद्धि अर्थं इह जन्मनि पूर्वजन्मनि जन्म जन्मांतर आर्जित समस्त पापक्षय निवारणार्थं सर्वेषां भक्तजनानां समस्त ईतिबाधा निवारणार्थं सांग सपरिवार गंगा गौरी समेत गौरीशंकर देवता प्रीत्यर्थं चंडीश्वर देवता अनुग्रह प्रसाद सिद्ध्यर्थं संकल्पित सर्वकार्य दिग्विजय अभिवृद्धि अर्थं सर्वतो मुख अभिवृद्धि अर्थं समस्त अपमृत्यु अकाल मृत्यु दोष परिहारार्थं सांग सपरिवार गंगा गौरी समेत गौरीशंकर देवता प्रीत्यर्थं प्रदोषकाल समये चंडीश्वर देवता ध्यान आवाहन षोडश उपचार पूजां सहित पंचामृत अभिषेक अर्चना पूजां अहं करिष्ये। आदौ गंगादि सर्वतीर्थजल देवता पूजां करिष्ये तदंग कलशाराधनं करिष्ये। कलशं गंधपुष्पाक्षतैरभ्यर्च्य कलशस्य दांट्लोనే నీళ్లు పోసుకోవచ్చుగా చెంబులోని ప్లాస్టిక్ గ్లాస్ తీసి చెంబులో तदंग कलशाराधनं करिष्ये। कलशं गंधपुष्पाक्षतैरभ्यर्च्य कलशं गंधपुष्पाक्षतैरभ्यर्च्य कलशस्य मुखे रुद्रः कंठे विष्णुसमाश्रितः मूले तत्र स्थितो ब्रह्ममध्ये मातृगणात्मकाः क्षौतु सागराः सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदोऽथ यजुर्वेदस्सामवेदो अष्टसर्वणः अंगे शतैकाः सर्वे कलशामृतमादृताः आकलशेषु धावति पवित्रे परिषिज्यते तैर्यज्ञे च वर्धते आपो वा इदं सर्वं विश्वा भूतान्यापः प्राणा वा आपः पशव आपो नमापो अमृतवापः सम्राडापो विराडापः स्मराडापश्चन्दाकुष्यापो ज्योतिकुष्यापो रजोकुष्यापः सत्यवापः सर्वा देवता आपो भूर्भुवस्वराभुवं गंगे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी च विख्याताः पञ्चगङ्गा प्रकीर्तिताः आयान्तु देवपूजार्थं नृतक्षयकारकाः कलशोदकेन पूजाद्रव्याणि तं प्रोक्ष्य देवम् आत्मानं संप्रोक्ष्य तदंग तवलपाకు తీసుకుని ఆ కలశం మీదట బోలించండి। ओम इमं मे गंगे यमुने सरस्वती सुदुद्रिस्तोमकुं सचता पुरुष्टिया अशक्तिजा वृद्धे वितस्तजा ऋषिकीयेषु नश्चादुषोमजा
आर्द्रञ्ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहमाञ्जुहो विश्वाहा गंगादि सर्वतीर्थजलाय नमः अस्मिन् कलशे आवाहितो भव अक्षत्रेण कलशालो आवाहितो भव स्थापितो भव सुप्रसन्नो भव सुस्थिरा भव स्थिरासनं गुरु गंगादि सर्वतीर्थजलाय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि सुवर्णदिव्यरत्नसिंहासनार्थं पुष्पाक्षतान् समर्पयामि पादयोः पाद्यं पाद्यं समर्पयामि गंगादि सर्वतीर्थजलाय नमः पादयोः पाद्यं पाद्यं समर्पयामि गंगादि सर्वतीर्थजलाय नमः అది కొట్టు ఆ గిన్నె తీసుకోండి చెప్తాను నీళ్ళు వదిలిపెడతాను ఆ గిన్నె गंगादि सर्वतीर्थजलाय नमः पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकस्नानम् आपोहिष्ठामयो भवस्तानमूर्ते दधातन महेरणार्दक्षसेजो पश्यपदमोरसस्तस्य भाजरदेहनः उशतीर्पमातरः तस्मारङ्गमामभोजस्य क्षजाडजन्मथा आपो जनयथाचनः गंगादि सर्वतीर्थजलाय नमः इदं शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रम् अभिवस्त्रादिवसनातिरुषाभिधेनो सुदुधा पूजमानः अभिचन्द्रावर्तपेनो हिरण्याभ्यश्वान्वथनो देवसोमा गंगादि सर्वतीर्थजलाय नमः वस्त्रार्थं पुष्पाक्षतान् समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्तादु आयुष्यमघ्र्यं प्रतिमुच्य शुभ्रं यज्ञोपवीतं परमस्तु तेजः यज्ञोपवीतार्थं पुष्पाक्षतान् समर्पयामि गन्धं गन्धद्वारान्दुराधर्षां नित्यपुष्टाङ्गरीशिनीम् ईश्वरीं सर्वभूतानान्तामिहोपक्वयश्रिगं गंगादि सर्वतीर्थजलाय नमः श्रीगन्धादिपरिमलद्रव्याणि समर्पयामि हरिद्रञ्जमयानि तन्देवि कल्याणदायिनि विलेपनं सुरश्रेष्ठी प्रीत्यर्थं प्रतिगृह्यतां गंगादि सर्वतीर्थजलाय नमः हरिद्राचूर्णकुङ्कुमविलेपनं समर्पयामि पुष्पाक्षतैः पूजयामि ओं भवाडदेवाय नमः ओं शर्वाडदेवाय नमः ओं ईशानाडदेवाय नमः ओं पशुपतये देवाय नमः ओं रुद्राडदेवाय नमः ओं उग्राडदेवाय नमः ओं भीमाडदेवाय नमः ओं महते देवाय नमः ओं भवस्य देवस्य पत्न्यै नमः ओं शर्वस्य देवस्य पत्न्यै नमः ओं ईशानस्य देवस्य पत्न्यै नमः ओं पशुपतेर्देवस्य पत्न्यै नमः ओं रुद्रस्य देवस्य पत्न्यै नमः ओं उग्रस्य देवस्य पत्न्यै नमः ओं भीमस्य देवस्य पत्न्यै नमः ओं महतो देवस्य पत्न्यै नमः सांगसपरिवारश्री गंगादि सर्वतीर्थजलाय नमः नानाविध परिमलपत्रपुष्पाक्षतपूजां समर्पयामि धूपं वनस्पत्युर्भवैर्दिव्यैर्नानागन्धैः सुसंयुतः आघ्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां गंगादि सर्वतीर्थजलाय नमः इदं धूपमाघ्रापयामि जगज्योतिन्दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि शुद्ध आचमनीयं समर्पयामि नैवेद्यम् ओं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धियो यो नः प्रचोदयात् अर्धन्त्वा सत्येन परिषिञ्चामि अमृतमस्तु गंगादि सर्वतीर्थजलाय नमः अत्यष्टालमुद्रार्धं नारिकेलशकलान् निवेदयामि ओं प्राणाय स्वाहा व्यानाय स्वाहा तवानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीं समर्पयामि ताम्बूलं पूगीफलैः सकर्पूरैर्नागवल्ली दलैर्युतं मुक्ता चूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां गंगादि सर्वतीर्थजलाय नमः सुवर्णदिव्यताम्बूलं समर्पयामि शुद्ध आचमनीयं समर्पयामि मङ्गलनीराजनम् ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरकरेभ्यः सर्वेभ्यः सर्वजर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः सम्राजं च विराजं च अभिश्रीर्याजनो गृहे लक्ष्मीराष्ट्रस्य यामुखे तजामासगुं सृजामती प्रमितिः गंगादि सर्वतीर्थजलाय नमः सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि प्रार्थनापूर्वकनमस्कारान् समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव मन्त्रपुष्पं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरकरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां
ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो गंगादिसर्वतीर्थजलाय नमः पादारविन्दयोः सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो अनेक कोटि प्रार्थनादि नमस्कारान् समर्पयामि पुनः पूजाञ्च करिष्ये छत्रमाच्छादयामि चामराभ्यां बीजरामि रुद्यन्दर्शयामि गीतं श्रावयामि आन्दोलिकानरोहयामि समस्त्रादिपचार भक्तिपचार शक्त्युपचार दर्भोपचार पूजां समर्पयामि अनया पूजया च अनया ध्यानावाहनादिपूजया च एतद्फलं गङ्गादि सर्वतीर्थजलदेवता सुप्रीता सुप्रसन्ना वरदा भवन्तु एतद्फलं परमेश्वरार्पणमस्तु मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरापूजितं मया देव परिपूर्णं तदस्तु ते లేచాడు అటు పక్కన ఆపేసాడు ప్రదక్షిణ